ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु भावकर्मार्थप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अधुना तावत् तस्मिन् प्रथमे पाठे अस्माभिः किं किं पठितं तदेकवारम् आदौ स्मरामः। वयं सर्वादौ तत्र सूत्रं पठितवन्तः। तेन तुल्यं क्रिया चेद्वतिः इति। तेन क्रिया यदि तुल्या वर्तते तर्हि वतिप्रत्ययः भवति तृतीयान्तात् इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र उदाहरणं मूले प्रदत्तं ब्राह्मणेन तुल्यं ब्राह्मणवदधिते इति। प्रत्युदाहरणमपि चर्चितं। क्रिया चेत् इति किं गुणतुल्ये मा भूत्, पुत्रेण तुल्यः स्थूलः इति एकमुदाहरणं पठितम्। उदाहरणान्तरं पठितं। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः दृष्टं। तत्र तस्येव इति। नाम तत्र इव तस्य इव इत्यस्मिन्नर्थे सप्तम्यन्तात् षष्ठ्यन्तात् च तत्र वतिप्रत्ययः भवतीति अर्थः सूत्रस्य दृष्टः। मथुरायाम् इव मथुरावत् सृघ्ने प्राकारः इति मथुरावत् इति उदाहरणम् अत्र अस्माभिः दृष्टं। चैत्रस्य इव चैत्रवत् मैत्रस्य भावः इति तत्र उदाहरणान्तरम् इदञ्च दृष्टं। ततः अनन्तरं तत्र तदर्हम् इति सूत्रम् अस्माभिः पठितम्। तत्र सूत्रस्य अस्माभिः अर्थः अपि दृष्टः। तत्र तदर्हम् इत्यस्मिन् अर्थे वत् प्रत्ययः भवति इति। तत्र तत् इति पदं तत्र कर्मणि द्वितीयान्तं भवति इत्यपि अस्माभिः दृष्टं। द्वितीयान्तात् अर्हति इत्यर्थे वतिः स्यात् इति सूत्रस्य अर्थः दृष्टः। उदाहरणं तु विधिम् अर्हति विधिवत् पूज्यते इति विधिवत् इति रूपं साधितं। तदनन्तरं तत्र सिद्धान्तः विशेषतया पठितः यत् क्रियाग्रहणं मण्डूकप्लुत्या अनुवर्तते। तेन यः नाम राजानम् अर्हति इति राजानम् अर्हति छत्रम् इति इत्यत्र राजवत् इति वतिप्रत्ययः न भवति इति तत्र भाष्यस्य अपि किञ्चित् विचारमादाय अस्माभिः अत्र चर्चितं। तदनन्तरं तस्य भावस्त्वतलो इति सूत्रं पठितम्। तत्र तस्य भावः इत्यस्मिन् अर्थे षष्ठ्यन्तात् त्वप्रत्ययः तल्प्रत्ययश्च भवति इति अस्माभिः ज्ञातं। सूत्रस्य अर्थः ज्ञातः। ततः प्रकृत्यन्यबोधे प्रकारो भावः इति तत्र भावशब्दस्य विशेषः कश्चन उक्तः। अन्ततः अस्माभिः तत्र व्याख्यादिषु पठितं यत् तत्र शब्दप्रवृत्तिनिमित्तं भावशब्देन विवक्षितं भवति इति। शब्दस्य प्रवृत्त्यर्थं यन्निमित्तं भवति तस्मिन् विद्यमानं तत्त्वम् इत्यर्थः इति भाष्यकैयटयोः स्पष्टतया उक्तमिति व्याख्यात्रा अपि उक्तम्। तत्र गोर्भावः गोत्वम् अथवा गोता इति उदाहरणद्वयम् अस्माभिः साधितं। तत्र चोक्तं त्वान्तं क्लीबं तलन्तं स्त्रियाम् इति तत्र
लिङ्गानुशासनस्य सूत्रद्वयम् अपि अस्माभिः अत्र पठितं प्रसङ्गानुरोधेन। त्व यस्य अन्ते भवति तत् नपुंसकलिङ्गे भवति, तल् यस्य अन्ते भवति तत् स्त्रीलिङ्गे भवति। अतः गोत्वं गोता इति रूपद्वयं तत्र अस्माभिः साधितम्। ततश्च अग्रे त्वतलोः अधिकारविधायकं सूत्रम् अस्माभिः पठितुम् आरब्धम्। आचत्वात् इति। तत्र ब्रह्मणस्त्वः अर्थात् तत्र 37 सूत्रात् पूर्वं त्वतलोः अधिकारो भवति। तत्र मूले उक्तमेव त्वतलौ अधिक्रियेते इति इत्यनयोः अधिकारः तत्र भवति इति भावः। सम्यक्। अतः तत्र ततः परम् उक्तम् अपवादैः सह समावेशनार्थं। तत्र पूर्वपक्षः अपि उत्थापितः यत् तस्य भावस्त्वतलु इत्यतः एव त्वतलोः अनुवर्तनं सर्वस्मिन्नपि तत्र अग्रे अपेक्षितेषु सूत्रेषु अनुवर्तनं भवितुम् अर्हत्येव खलु। तर्हि अयम् अधिकारारम्भः कुतः व्यर्थः खलु। अतः तस्य उत्तरत्वेन उक्तम् अपवादैः सह समावेशार्थम् एवं खलु। नाम अग्रे इम्निजादयः अपवादाः पठिष्यन्ते, तैः सह एते एते तत्र नाम प्रवर्तेताम्। अनयोः द्वयोः अपि प्रवृत्तिः स्यात्। कयोः? त्वतलोः इति। नाम त्वतलोः सर्वात्मना बाधं कृत्वा इम्निजादयः अपवादः न प्रवर्तेरन्, तैः सह समावेशः त्वतलोः अनयोः उत्सर्गयोः भवतु एतदर्थं तत्र अयम् अधिकारः विशेषेण अत्र आरब्धः वर्तते इति अस्माभिः चर्चा काचित् क्रियमाणा वर्तते। अस्यामेव चर्चायां गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। तत्र पृथ्वादिभ्यं निज्वा इत्यादिविहितैः आदिसूत्रेण तत्र अन्यानि अपि अग्रे सूत्राणि वर्तन्ते, अनुपदमेव पठिष्यन्ते। इत्यादिविहितैः इम्निजादिभिः अपवादैः समुच्चयार्थमित्यर्थः। तैः सह समुच्चयार्थं पृथ्वादिभ्यं निज्वा इति सूत्रं पठ्यते इति भावः। अग्रे उच्यते असति त्वेतस्मिन्नधिकारसूत्रे। नाम इदम् अधिकारसूत्रं यदि न स्यात् उत्तरत्र इमिनजादिविधिषु त्वतलोरनुपस्थितिः स्यात् इति उक्तं। गतपाठे एषा अन्तिमा पङ्क्तिः, गतपाठस्य अन्ते एषा पङ्क्तिः व्याख्यायाः अस्माभिः पठिता। तत् त्वतलोः अनुपस्थितिरेव न भवेत्, परन्तु अग्रे अपवादाः ये सन्ति ते अपवादाः सर्वात्मना त्वतलौ प्रबाध्य न प्रवर्तन्ताम्, परन्तु अपवादो भवतु त्वतलोः अपि पक्षे त्वतल्भ्यामपि पक्षे रूपं तत्र स्यात्। अतः त्वप्रत्ययोपि तल्प्रत्ययोपि इम्निज् प्रत्ययोपि अन्यः कश्चन विहितश्चेत् सोऽपि ते सर्वे प्रत्ययाः भविष्यन्ति। नाम अपवादाः अत्र बाधकाः न भवन्ति, नाम व्यावर्तकाः न भवन्ति उत्सर्गस्य। एतदर्थम् अत्र आचत्वात् इति अधिकारः आरब्धः इति एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयञ्च प्रथमः पाठः भावकर्मार्थप्रकरणस्य प्रवृत्तः। अधुना तावत् द्वितीयः पाठः तद्धितेषु भावकर्मार्थप्रकरणस्य आरब्धो भवति। तत्र व्याख्यातुः एव पङ्क्तिम् अनुसृत्य अस्माभिः अग्रे गन्तव्यम् अस्ति। कथयति प्रत्यक्षनिर्दिष्टैः। तत्र किञ्चित् लेखनदोषः मम टीकायां जातः वर्तते। निर्दिष्टैः इति तत्र कर्तव्यं। प्रत्यक्षनिर्दिष्टैः इमनिजादिविशेषैः
अग्रे ये वक्ष्यन्ते शान्ताकाङ्क्षत्वात् इति। तैः तत्र शान्ता आकाङ्क्षा अथवा शान्ता आकाङ्क्षा शान्ताकाङ्क्षा शान्ताकाङ्क्षायाः भावः शान्ताकाङ्क्षत्वं नाम शान्ता आकाङ्क्षत्वात् नाम विशेषतया यदा शास्त्रम् आरब्धं तदा तत्र उत्सर्गस्य नाम यस्मात् उपसर्गात् उपरिष्टात् अथवा यस्य उपसर्गस्य उपरिष्टात् अपवादः यदि आरब्धः तर्हि उत्सर्गस्य तु आकाङ्क्षा एव न जायते खलु, सः तु बाधितः एव भवति खलु उत्सर्गः। इमनिजादयः एव प्रवर्तेरन् न तु त्वतलोः अपि प्रवृत्तिः स्यात् इति। अतः तदेव गतपाठस्य अन्ते यः प्रसङ्गः जायमानः आसीत् स एव अस्माभिः अत्र अधुना पठ्यमानः अस्ति तावदेव। सम्यक् कथयति अन्यथा प्राग्दिव्यतोण् इति अधिकृत्य अणः अत इञ इत्यादावपि प्रवृत्तिः स्यात् इति भावः इति। एवं खलु प्राग्दिव्यतोण् इत्यधिकृत्य इति अधिकारः तत्र उच्यते इति अधिकृत्य इति न इति अधिकृतस्य अणः अत इञ इत्यादावपि अत इञ इत्यादि क्षेत्रे अपि प्रवृत्तिः स्यात्, तत्रापि तस्य प्रवर्तना स्यात्। एवं खलु नाम यदि अत्र भावः कः नाम एतं विषयं कं विषयं यत् उत्सर्गः बाधितः भवति अपवादेन। सम्यक् इति एतं विषयम् आचत्वात् इति ज्ञापयत् वर्तते अत्र। एवं खलु यदि उत्सर्गः अपवादत्वेन बाधितः एव न स्यात् तर्हि आचत्वात् इति किमर्थम् अत्र मध्ये अधिकारं वदेत् वा न वा? आचत्वात् इति अधिकारं किमर्थं मध्ये वदेत्? अतः एतद् ज्ञापकाभावात् तत्र अत इञ इत्यस्य प्रसङ्गे प्राग्दिव्यतोण् इति अणः उत्सर्गस्यापि प्रवृत्तिः स्यात्, उभयोः अपि प्रवर्तना स्यात्। एवं खलु अतः आचत्वात् इति अधिकारारम्भः अत्र सूचयन् अस्ति। कः किं सूचयति? यत् तत्र उत्सर्गस्यापि इतः परं समावेशः भवतु, तदर्थं विशेषेण अत्र अधिकारारम्भः क्रियमाणः वर्तते। अन्यथा उत्सर्गस्य अपवादेन समावेशः न भवति, अपवादः उत्सर्गं प्रबाध्य एव प्रवर्तते। अत्र तथा न भविष्यति अग्रे। तद् यथा यथा वयम् अग्रिमाणि सूत्राणि पठिष्यामः, रूपसिद्धिं करिष्यामः, तत्र ज्ञास्यते। यत्र वयं त्वप्रत्ययमपि करिष्यामः, तल्प्रत्ययमपि करिष्यामः, अपि च तत्र प्रत्ययान्तरं किमित्युच्यते इमनिजादीन् प्रत्ययान् अपि करिष्यामः। सम्यक् अग्रे कथयति व्याख्याता किं कथयति? प्रयोजनान्तरमाह नाम अस्य मध्ये अधिकारारम्भस्य अन्यदपि प्रयोजनं कथयति। किं? गुणवचनादिभ्यः इति मूले पश्यन्तु। गुणवचनादिभ्यः कर्मणि विधानार्थं चेदम् इति। नाम गुणवचनादयः ये शब्दाः वर्तन्ते पठिष्यन्ते अग्रे, तेभ्यः कर्मणि कर्मार्थे विधानायापि अयम् अधिकारः अत्र लब्धः वर्तते। कथयति? अन्यथा भावे अर्थे सावकाशयोः त्वतलोः भावार्थे त्वतलौ विहितौ खलु, तस्य भावस्त्वतलौ। कर्मण्यर्थे गुणवचनादिभ्यः
विशेषविहितत्वेन श्ययाबाधप्रसङ्ग इति भावः इति। एवं खलु? तत्रापि सैव गतिः स्यात्। भावे विहितौ वर्तेते कौ त्वतलौ। तयोः उभयोऽपि कर्मण्यर्थे गुणवचनादिभ्यः विशेषविहितेन कः विहितः विशेषेण गुणवचनेभ्यः शब्देभ्यः श्यञ् प्रत्ययः विहितः वर्तते। अचिरेण अस्माभिः अग्रे पठिष्यते तच्च सूत्रं। गुणवचनब्राह्मणादिभ्यः कर्मणि च इति। एवं खलु? अतः तेभ्यः नाम श्यया तत्र बाधप्रसङ्गः स्यात्, नाम त्वतलोः बाधः एव स्यात् इति। अतः गुणवचनादिभ्यः कर्मणि अपि त्वतलोः विधानं कर्मण्यपि भवतु इति एतदर्थं तत्र अयम् अधिकारः अत्र आरब्धः वर्तते। तर्हि इतः अग्रे तद् भावार्थे अपि कर्मार्थे अपि प्रत्ययाः भविष्यन्ति, त्वतलौ अपि भविष्यतः। किञ्च अपवादाः ये उक्ताः तेऽपि भविष्यन्ति। अपवादः अत्र त्वतलोः उत्सर्गभूतयोः अनयोः बाधकाः न भविष्यन्ति इति भावः। समीचीनम्। अग्रे कथयति व्याख्याता, नन्वेवमपि आत्वादित्येवास्तु। सूत्रं किमुक्तमस्ति? आचत्वात् इति। नाम तत्र च-ग्रहणस्य अपेक्षा नास्ति इति उच्यमानं वर्तते। एवमपि आत्वात् एतावदेव सूत्रं भवतु। कथयति स्वरितत्वादेव पूर्वसूत्रात् इह, नाम स्वरितत्वम् अस्ति एव खलु। पूर्वसूत्रे यस्य अनुवर्तनमपेक्षितं त्वतलोः खलु अनुवृत्तिः अपेक्षिता। अतः स्वरितत्वादेव पूर्वसूत्रात् इह स्वरितेनाधिकारः इति अस्माभिः पठितमेव अस्ति। त्वतलोः अनुवृत्तिसिद्धेः, नाम त्वतलोः अनुवृत्तिः तु स्वरितत्वादेव प्राक्तनसूत्रात् तत्र भवितुम् अर्हति स्म खलु। च ग्रहणं कृतं कुतः? कथयति सिद्धेः तदनुकर्षणार्थश्चकारः व्यर्थः। अतः त्वतलोः अत्र आनयनाय आचत्वात् इति सूत्रं पठित्वा सूत्रे च इत्यस्य ग्रहणं चकारग्रहणं यत् कृतं वर्तते तद् व्यर्थं, तन्न कर्तव्यम् इत्यत आह। अतः कथयति, किं कथयति पश्यन्तु। चकार इति मूले पश्यन्तु। चकारः नैस्नैभ्यामपि समावेशार्थः इति। नाम तद् पूर्वं नैस्नयं पठितौ खलु अस्माभिः। स्त्रीपुंसाभ्यां नैस्नयं भवनात् इति खलु पठितम्। अतः कथयति, किं कथयति? नाम नैस्नैभ्यां सह अपि त्वतलोः समावेशः भवतु, तदर्थम् अत्र चकारः पठितः वर्तते। व्याख्याता कथयति, अन्यथा त्वतलौ स्त्रीपुंसाभ्यां न स्याताम्। एवं किल? अपेक्षितौ तु स्त्रीशब्दादपि पुंशब्दादपि, पुंस इति शब्दादपि। तर्हि स्त्रीपुंसाभ्यां न स्याताम् यदि च ग्रहणम् अत्र न क्रियेत। कथयति कुतः? अन्यत्र तयोः सावकाशत्वादिति भावः। तयोः अन्यत्र अन्येषु अर्थेषु अन्यत्र प्रवृत्त्यर्थम् अस्ति पर्याप्तः अवसरः, सावकाशत्वं वर्तते। तर्हि प्रकृते च ग्रहणस्य अभावात् तयोः अत्र प्रवृत्तिरेव न स्यात् इति भावः। इति च ग्रहणविषये अपि सिद्धान्तः उक्तः, नाम च ग्रहणस्य सार्थक्यं कुतः। समीचीनम्। तत्र पश्यन्तु, उदाहरणानि पश्यामः अधुना। मूले पश्यन्तु, स्त्रियाः भावः स्त्रयीणम् इति। तत्र स्त्री इति शब्दः वर्तते, अतः प्रकृते तदेव स्त्रियाः क्षन्तव्य स्त्रीपुंसाभ्यां नैस्नयो भवनात् इत्यनेन सूत्रेण तत्र
नै प्रत्ययः भवति। सम्यक्। तर्हि अग्रे वयं कार्यं जानीमः। स्त्री नै आदिवृद्धिः स्त्रै न णत्वं भवति। स्त्रैण सुप्रत्ययः तस्य स्थाने अं पूर्वरूपं च विधाय स्त्रैणम् इति रूपं वयं प्राप्नुमः। सम्यक्। एवं त्वप्रत्ययोऽपि भवति, तल् अपि भवति। त्वप्रत्ययपक्षे स्त्री त्वं स्त्रियः बहवः इत्यस्मिन् अर्थे। सम्यक्। तस्य च नपुंसकत्वं भवति इति वयं जानीमः। स्त्रीता एवं तल् प्रत्ययः भवति, तलः पक्षे तत्र टाप् भवति। स्त्रीता इति च रूपं तत्र सिद्धं भवति। सम्यक्। ततः पौंस्नम् इति कथं विग्रहः? पुंसो भावः। पौंस्नं पुंसशब्दात् स्नै प्रत्ययः। तत्र व्याख्याता कथयन् अस्ति, संयोगान्तलोपे पुमः खय्यं परे इति रुत्वम्। एवं किल। तत्र संयोगान्तलोपे नाम सकारस्य लोपः भवति। पुंस् अनुस्वारसकारयोः संयोगः भवति, तत् सकारस्य लोपः भवति। स्नै स्नयः स्न अवशिष्यते। आदिवृद्धि पौंस्न कथयति पुमः खय्यं परे इति रुत्वं। नाम पुम् इत्यत्र मकारः अस्ति, तस्य रुत्वं भवति खलु। कथयति पाक्षिकौ अनुनासिकानुस्वारौ तस्य रुत्वं भवति। तस्माच्च पूर्वं विद्यमानस्य अनुस्वारः भवति क्षन्तव्यः। पुमः खय्यं परे खै अम्परे पुमः मकारस्य स्थाने रुत्वं भवति इति खलु तस्य अर्थः। आम्, तर्हि पुंस्कोकिलः इत्यादीनि रूपाणि खलु अस्माभिः साधितानि। तर्हि तदेव कथयनस्ति, पाक्षिकौ अनुस्वारविसर्गौ अत्र भवतः इति भावः। एवं खलु। अर्थात् पौंस्न इत्यपि रूपं भवति विसर्गपक्षे। रुत्वं भवति, रुस्थाने विसर्गः भवति। क्षन्तव्यः, अनुस्वारविसर्गौ इति न उक्तवान् खलु, पाक्षिकौ अनुनासिकानुस्वारौ इति। एवं खलु। अपि च प्रत्ययः कः अत्र विहितः? पुंसि इति शब्दात् स्नै प्रत्ययः खलु विवक्षितः भवति इति खलु। तर्हि अम्परः खञ् अस्ति वा? अस्ति। स्नै पुम् स्नै तादृशः खै परतः अपेक्षितः। खप छठ चट तौ कपै। अत्र किञ्चित् प्रक्रियायां दोषः अस्ति इति भाति, अथवा अस्माभिरेव नावगतं। पश्यन्तु, पुमः यदि रुत्वं कर्तव्यं तर्हि अम्परः खै खलु अपेक्षितः। नैव नैव नैव, तत्त्वबोधिनीकारेणापि उक्तमस्ति, तर्हि विचिन्त्यैव उक्तं स्यात्। पश्यन्तु, तत्त्वबोधिन्यां पश्यन्तु, पौंस्नं पुंवत्वं पुंस्त्वं। तर्हि पौंस्नम् इत्यस्य विषये खलु उच्यमानं वर्तते मूले। अपि च व्याख्यात्रापि तत्त्वबोधिनीकारः अपि कथयति, संयोगान्तलोपे पुमः खय्यं परे इति रुत्वं पाक्षिकानुस्वारविसर्गौ विसर्गे कृते सत्वम् इति। पाक्षिकानुनासिकानुस्वारौ पाक्षिकौ अनुनासिकानुस्वारौ इति अस्तु, विसर्गे कृते सत्वम् इति अस्तु, अङ्गीकुर्मः। परन्तु पश्यन्तु, अत्र पौंस् स्नै स्नयः स्न इति खलु अवशिष्यते। ततः पूर्वं तत्तु बालमनोरमायामेव पश्यन्तु, ततः पूर्वं तत्र संयोगान्तलोपः उच्यमानः वर्तते।
अर्थात् पुंस् इति शब्दे यः सकारः तस्य लोपः भवति। समीचीनं। पुमः खय्यं परे इत्यनेन ऋत्वं। कस्य ऋत्वम्? एवं किल। पुम् इत्यत्र यः मकारः वर्तते तस्य ऋत्वं। परन्तु पुम् इत्यस्मात् शब्दात् परतः अम्परः खै अस्ति वा? तादृशः खै प्रत्याहारस्थः वर्णः अग्रे अपेक्षितः। यस्मात् परतः अम् प्रत्याहारस्थः वर्णः भवतु। पुम् स्न इति खलु स्थितिः वर्तते। पुं स्न इत्यवस्थायां खय इति प्रत्याहारः अस्ति। ख फ छ ठ थ च ट तौ क प। स्नयः सकारः यः अस्ति सः खै प्रत्याहारे कथम् अन्तर्भवति, अथवा पुमः खय्यं परे इत्यस्य सूत्रार्थः मया तर्हि सम्यक्तया न ज्ञायमानः अस्ति। पश्यामः। आं तत्र उच्यते अम्परे खै नाम तादृशः खै प्रत्याहारस्थः वर्णः परतः अपेक्षितः यस्मात् परतः अं स्यात्। यथा पुंस् कोकिलः इत्यत्र कुर्मः खलु, तत्र कोकिलः इत्यत्र ककारः खै प्रत्याहारस्थः वर्णः वर्तते, ततः च परतः अं वर्तते, तत्र सङ्गच्छते। परन्तु प्रकृते स्न इति प्रत्ययः कृतः अस्ति भोः, पौंस् स्न इति। एवं खलु। तत्र कथं वा पुमः खय्यं परे इति भवितुम् अर्हति इति मया न ज्ञायते। स्नयः सकारः तु तथैव तिष्ठति, तस्य इति संज्ञा न भवति खलु इति स्पष्टं खलु। अतः सः यः सकारः वर्तते सः सकारः खै प्रत्याहारे एव नास्ति सर्वादौ। खै प्रत्याहारात् बहिर्भूतः वर्तते। अम्परे खै इति उक्तं खलु, पुमः खय्यं परे। तस्मात् परतः अम् अस्ति वा तत् पश्यामः। इति चेत् हयवरट् ञमगणनम् अस्ति, सः कः? नकारः। एवं खलु। खै प्रत्याहारः खप झटत झटतो इत्यस्य खकारादारभ्य कपै इत्यस्य यकारात् पूर्वम्, अर्थात् यकारेण, तर्हि तत्र ख फ छ ठ थ च ट त क प एते दशवर्णाः अन्तर्भवन्ति। अत्र सकारः नास्ति खलु। यः स्नै सकारः वर्तते सः अत्र क्व वर्तते? नास्ति खलु। वा न वा? अतः पाक्षिकौ अनुस्वारविसर्गौ इति यदुक्तं तद् नितान्तं मम तु भ्रमजनकम् इति भाति। तत्त्वबोधिन्यामपि उक्तम्, अतः मम अत्र संशयस्य दार्ढ्यं जातम् अस्ति। पश्यन्तु, तत्र संयोगान्तलोपे पुमः खै इति ऋत्वम् संयोगान्तलोपः अङ्गीक्रियते। पुंस इति अनुस्वारसकारयोः मध्ये संयोगः वर्तते, तद् सकारस्य लोपः भवति, संयोगान्तलोपः भवति। परन्तु ऋत्वं पुम् इत्यस्य नाम सकारः यदि गतः तर्हि मकारः अवशिष्यते। सकारकारणात् मकारस्य अनुस्वारः आसीत्, पुम् इति अवशिष्यते। तर्हि मकारस्य ऋत्वं कथं वा भवितुम् अर्हति? यतोहि परतः खै प्रत्याहारस्थः वर्णः एव नास्ति। एवं खलु। आम्, पौंस्नम् इति यद् मूले रूपं दत्तम् अस्ति, मूले पश्यन्तु अनुनासिकयुक्तं रूपं न दत्तम् अस्ति, तस्य तु साधनाय क्लेशः नास्ति। वा न वा? तत्र तु पुंस् स्नै आदिवृद्धिः, पौंस् स्नै, संयोगान्तस्य लोपः इत्यनेन पौंस् इत्यस्य सकारस्य लोपः भवति। पौंस्न पौंस्न इति रूपं सिद्धं भवति, कः क्लेशः? परन्तु पुमः खय्यं परे इति कीदृशीं व्युत्पत्तिम् आश्रित्य एतैरुक्तम् इति मया तु नैव ज्ञायमानं वर्तते। अथवा पुंस्त्वविषये इदम् उच्यमानं वर्तते वा इति
अपि द्रष्टव्यम्। अस्तु, तत्रापि पश्यामः। पौंस्नमिति तु सिद्धम्, एवं खलु। पुंस्त्वम् इत्यस्य विषये अग्रे कथयन् अस्ति, मूले रूपं दत्तमस्ति खलु। तत्र पुंस् त्व, तत्र त्वप्रत्ययः खलु, सत्यं त्वप्रत्ययः अस्ति। पुंस् इत्यत्र यः वर्तते सकारः, तस्य संयोगान्तलोपेन, संयोगान्तस्य लोपः इत्यनेन लोपः भवति, एवं खलु। अत्रापि भवेदेव खलु। यथा स्नै प्रत्ययः स्वादिः भवति परतः, स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं वर्तते कस्य, पुंस् इत्यस्य। तद्वत् त्वप्रत्यये परतः अपि पुंस् इत्यस्य पदत्वमस्ति एव खलु, स्वादिप्रत्यये परतः, स्वादिषु सर्वनामस्थाने इत्यनेन, तस्य भावस्त्वतलौ इत्यनेन च तत्र त्वप्रत्ययः, नाम अत्रैव त्वप्रत्ययस्य प्रसङ्गः वर्तते खलु। अतः त्वप्रत्यये परतः पुंस् इत्यस्य यः सकारः तस्य लोपः स्यात्। सत्यं सत्यं सत्यम्। इदानीं किञ्चित् ज्ञायमानं वर्तते, एवं खलु। तस्य सकारस्य लोपः स्यात्, लोपः जातः किल। इदानीं यः पुम् इत्यस्य मकारः वर्तते, तस्य मकारस्य पुमः खय्यं परे इत्यनेन सूत्रेण ऋत्वं, तस्य विसर्गत्वं, विसर्गानन्तरं सत्वम्, अतः पुंस्त्वम् इति सिद्ध्यति। एवं, सम्यक्। परन्तु तत्र भवन्तः अवधानं कुर्वन्तु, बालमनोरमायां सः किं कथयन् अस्ति। तत्त्वबोधिनिकारस्य तु सङ्गतिः अस्ति, तत्र सङ्गतिः अस्ति। सः किं कथयति, पौंस्नं पुंस्त्वम् इति, तदनन्तरं कथयति संयोगान्तलोपे, नाम संयोगान्तलोपे इति यः विषयः, सः विषयः पुंस्त्वविषये अस्ति। अवधानं कुर्वन्तु, पौंस्नविषये नास्ति सः विषयः। एषः किं कथयति पश्यन्तु, संयोगान्तलोपे पुमः खय्यं परे ऋत्वं पार्षिकानुस्वारविसर्गो इत्यादि कृत्वा सप्तमं अनन्तरं कथयति एवं पुंस्त्वम्। अत्रैव गडबड जातमस्ति वस्तुतः। पौंस्नविषये एषा रूपसिद्धिः नास्ति भोः, पुंस्त्वविषये एव एषा रूपसिद्धिः अस्ति। अतः अस्य बालमनोरमाकारस्य इदम् अपेक्षितमासीत्, किं, यत् पौंस्नम् इति उक्तवान् खलु, पौंस्नं, तदनन्तरं स्थूलाक्षरैः लिखेत्, किं, पुंस्त्वं, तदनन्तरं संयोगान्तलोपे इत्यादि तत्र वदेत् इति भावः। अतः अस्तु, चिन्ता नास्ति। अस्माकं संशयः उत्पन्नश्चेत् तत्र चिन्तनात् परं समाधानमपि अस्माभिः अत्र स्वयमेव प्राप्तम्। तदेव चिन्तनेन सर्वविधोऽपि विषयः उपस्थितः भवति। अतः भवन्तः अपि अवश्यम् अत्र अवधानं कुर्वन्तु। पौंस्नम् एतदनन्तरं या पङ्क्तिः उक्ता वर्तते, संयोगान्तलोपे पुमः खय्यं परेति ऋत्वं पाक्षिक अनुनासिकानुस्वारौ विसर्गे कृते सत्वं, तद् पौंस्नम् इत्यस्य विषये न उक्तं वर्तते, परन्तु पुंस्त्वम् इत्यस्य विषये उक्तं वर्तते। तत्र एवं पुंस्त्वम् इति उक्तवान् खलु बालमनोरमाकारः, तत्र एवम् इति अपसारणीयमेव, तद् अङ्कन्या रौण्ड् कृत्वा तत्र कट् एव कर्तव्यं। पुंस्त्वं यदस्ति तद् संयोगान्तलोपे इत्यतः या पङ्क्तिः आरब्धः, तत्र पुंस्त्वम् आनीय स्थापनीयम् इति तत्र विशेषः द्रष्टव्यः। समीचीनम्। अस्तु, चिन्ता नास्ति, एतेन व्याजेन पठितस्य वा अत्र सम्यक्तया आलोडनं सम्पन्नम्। आम्, तत्त्वबोधिनिकारेण निर्भ्रान्तं लिखितम् अस्ति,
तेन पौंस्नमादौ लिखितं, तदनन्तरं पुंस्त्वम् इति लिखितं। पुंस्त्वम् इत्यत्र तु सकारः पुमःखय्यं इत्यनेन एव लभ्यते। तत्र च त्वम् इत्यस्य तकारः खै प्रत्याहारेऽन्त्र भवति। खप झट त चट तव तव त, ततः परतः च वकारः अस्ति, स च अं प्रत्याहारे अन्तर्भवति एव। सम्यक्, अतः क्लेशो नास्ति। पुंस्ता इत्यत्रापि तद्वदेव। पुंस्ता अं, तत्रापि तल् इति अस्ति खलु, त इति, तत्रापि अं परः खै अस्ति एव तकारः, तस्मात् परतः अम् अ अस्ति तत्रापि। तलः पक्षे अपि पुंस्ता इति रूपं सिद्धं भवत्येव। सम्यक्। तर्हि तत्र पश्यन्तु। तर्हि अत्र नैष्णयोः अपि प्रवर्तनम् अभूत्, त्वतलोरपि प्रवर्तनम् अभूत्। समाने अर्थे तत्र स्त्रैणं, स्त्रीत्वं, स्त्रीता अथवा पौंस्नं, पुंस्त्वं, पुंस्ता इत्यादीनि रूपाणि अस्माभिः साधितानि। समीचीनम्। अग्रे कथयति। तत्र वयं व्याख्यातारं पश्यामः। किं कथयति चेत्, सवनादिषु पाठात् किं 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 ततः पूर्वं तत्र ह्रस्वात् तादौ तद्धिते इति षत्वं तु न भवति इति। क्व पुंस्त्वं, पुंस्ता, पुंस्ता, पुंस्त्वम् इत्यादिषु सकारस्य षत्वं तु न भवति। केन? ह्रस्वात् तादौ तद्धिते इत्यनेन। कुतः पुंस्त्वं न भवति? सवनादिषु पाठात् इति। प्रायः पुंस् इति शब्दविषये उच्यमानमस्ति। पुमान् शब्दः अथवा पुंस् शब्दः तत्र सवनादिगणे पठितः वर्तते। सवनादिगणे पठितेषु शब्देषु तत्र षत्वं न भवति इति उच्यते। तच्च वयम् अग्रे पठिष्यामः। अतः तस्मिन् गणे पाठसामर्थ्यात् प्रकृते ह्रस्वात् तादौ तद्धिते इत्यनेन सूत्रेण षत्वं तु न शङ्कनीयम् इति भावः। सम्यक्। इति एतावान् विशेषः तत्र आचत्वात् इति सूत्रगतः भवति। समीचीनम्। इदानीं वयं तत्र अग्रिमं सूत्रं पठामः। तच्च वर्तते एवम्। ननै पूर्वात् तत्पुरुषादचतुरसङ्गतलवणवटयुधकतरसरसेभ्यः इति। तत्र साक्षात् आचत्वात् इति सूत्रसमनन्तरमेव इदं सूत्रं पठ्यते अष्टाध्याय्याम्। अस्य पदस्य, अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। प्रथमं पदं भवति न इति। एवं खलु? तद् अव्ययं भवति। द्वितीयं पदं भवति सूत्रे नै पूर्वात् इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं पदं भवति। तृतीयं पदं भवति तत्पुरुषात्, अत्रापि पञ्चमीविभक्तिः वर्तते। चतुर्थं पदं भवति अचतुरसङ्गतलवणवटयुधकतर, पुनः वदामि, क्षन्तव्यः, अचतुरसङ्गतलवणवटयुधकतरसरसेभ्यः इति तत्र पञ्चम्यन्तं पदं भवति। समीचीनम्। तत्र द्वितीयं पदं दृष्टं खलु, नै पूर्वात्, तस्य विग्रहः ज्ञातव्यः। नै पूर्वः यस्मिन्, सः नै पूर्वः, तस्मात् नै पूर्वात् बहुव्रीहिसमासः भवति। चतुर्थं च पदं दृष्टं खलु, अचतुरसङ्गतलवण इत्यादि, तस्य विग्रहं पश्यामः। अवधानेन पश्यन्तु, शृण्वन्तु। चतुरश्च, सङ्गतश्च, लवणश्च, वटश्च, युधश्च, कतश्च, रसश्च, लसश्च। तत्र चतुरसङ्गतलवणवटयुध
कतरसलसाः। एवं किल। ततः पुनः अत्र नञ् तत्पुरुषः क्रियते। एतावता इतरेतरयोगद्वन्द्वः सम्पन्नः, ततः नञ् तत्पुरुषः क्रियते। कथं? न चतुरसङ्गतलवणवटयुधकतरसलसाः भवन्ति अचतुरसङ्गतलवणवटयुधकतरसलसाः। तेभ्यः तेभ्यः अचतुरसङ्गतलवणवटयुधकतरसलसेभ्यः इति प्रकृते पश्यन्तु। इतरेतरयोगद्वन्द्वनञ् तत्पुरुष इतरेतरयोगद्वन्द्वगर्भनञ् तत्पुरुषसमासः अस्मिन् पदे भवति। सम्यक्। प्रकृतसूत्रं प्रति तस्य भावस्त्वतरौ इत्यनुवर्तते। ज्ञाप्रातिपदिकात् तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। व्याख्याता कथयति, व्याख्यातारं पश्यामः। कथयति इतः परमिति मूले इङ्गितं कुर्वन् अस्ति। मूले पश्यन्तु। इतः परं ये भावप्रत्ययाः ते नञ् तत्पुरुषात् न स्युः इति। एवं किल। नाम अस्मात् परतः ये भावप्रत्ययाः भवन्ति। एवं खलु। इतः परं ये भावप्रत्ययाः ते नञ् तत्पुरुषात् न स्युः। व्याख्याता कथयति इतः परमिति नाम त्वतल् विधेः ऊर्ध्वम् इत्यर्थः। नाम इतः परं कुतः? त्वतल् विधेः ऊर्ध्वं नाम तस्य भावस्त्वतलौ इत्यतः अनन्तरम् इत्यर्थः, न तु अस्मादेव सूत्रात् अनन्तरम् इति। कथयति नञ् पूर्वात् इत्युत्तरस्य प्रतिषेधः इति भाष्यात् इति भावः इति। नञ् पूर्वात् इत्युत्तरस्य प्रतिषेधः इति भाष्ये उक्तम् अतः। एवं खलु। किं पुनः पश्यन्तु मूले इतः परं ये भावप्रत्ययाः ते नञ् तत्पुरुषात् न स्युः, नञ् तत्पुरुषात् न भवन्ति, नञ् तत्पुरुषात् इत्युत्तरस्य प्रतिषेधः इति भाष्ये अपि उक्तम्। एवं खलु। न नञ् पूर्वात् इति सूत्रे अपि अस्ति एव किल। कथयति चतुरादीन् वर्जयित्वा इति। नञ् तत्पुरुषात् नञ् तत् भावप्रत्ययाः ये वर्तन्ते, इतः परं भावप्रत्ययाः ते नञ् तत्पुरुषात् न भवन्ति। नञ् तत्पुरुषस्थः समासः यदि वर्तते तर्हि तस्मात् भावप्रत्ययः न भविष्यति। यः कोऽपि भावप्रत्ययः अग्रे अग्रे वक्ष्यते सः। चतुरादीन् वर्जयित्वा, परन्तु प्रकृते नञ् तत्पुरुषसमासे यदि एते चतुरादयः ये चतुरसङ्गतलवण इत्यादयः यदि सन्ति तत्र अयं नियमः न प्रवर्तते इति भावः। कथयति व्याख्याता चतुरादीन् इति। तत्र उच्यते चतुरसङ्गतलवणवटयुधकतरसलस एतान् वर्जयित्वा इत्यर्थः। तत्र च विग्रहः अस्माभिः दृष्टः एव। सम्यक्। तत्रोदाह्रियते। एवं किल। अपतित्वम् इति। कथयति इह पत्यन्तपुरोहितादिभ्यः इति यक् न भवति। सम्यक्। अपतित्वम् इत्यत्र। अपि च पश्यन्तु इतः परं नाम कुतः परम् इति स्पष्टता जाता खलु। त्वतल् विधेः ऊर्ध्वं न तु त्वतल् विधायकम् अथवा त्वतल् प्रत्ययौ अपि अत्र निषेधितौ स्तः। सम्यक्। ततः ऊर्ध्वं ये केऽपि भावप्रत्ययाः अत्र प्रकरणे उक्ताः वर्तन्ते ते नञ् तत्पुरुषात् न भवति। तादृशेषु वर्तते कः यक्। स च केन विधीयते? पश्यन्तु व्याख्याता कथयति इह पत्यन्तपुरोहितादिभ्यो यक् इति सूत्रमेव वर्तते। इति यक् न भवति। तेन सूत्रेण यक् इति प्रत्ययः न भवति इति भावः। सम्यक्।
अतः तत्र त्वप्रत्ययः एव भवति। यतः अपति न पतिः अपतिः इति शब्दः पत्यन्तः वर्तते। पत्यन्तेभ्यस्तु यक् भवति, अग्रे वक्ष्यते भावप्रत्ययः यक् भवति, एवं खलु। सैनापत्यम् इत्यादीनि रूपाणि प्रायः अग्रे पठिष्यन्ते। परन्तु सः अत्र पत्यन्तत्वे सत्यपि न भवति। कुतः? यतोहि नै तत्पुरुषः वर्तते, अतः तत्र त्वप्रत्ययः एव भवति। सम्यक्। अपतेः भावः इति विग्रहः अत्र उच्यते। अपति ङस् इत्यस्मात् यक् प्रत्ययस्य प्राप्तिः आसीत्, तस्य यकः निषेधः क्षन्तव्य ननै तत्पुरुषात् ननै पूर्वात् तत्पुरुषाद् अचतुरसङ्गत क्षन्तव्यः, पुनः पठामि। ननै पूर्वात् तत्पुरुषाद् अचतुरसङ्गतलवणवटयुधकतरसेभ्यः इत्यनेन तस्य निषेधः उच्यते। अतः तस्य भावस्तु खलु इत्यनेन त्वप्रत्ययः एव अत्र भवति। अपतित्व सु अं पूर्वरूपं च विधाय अपतित्वम् इति रूपं स प्राप्नुमः इति भावः। सम्यक्। तर्हि इति एकम् उदाहरणमत्र दृष्टम्। अग्रे पश्यन्तु। तत्र किमुच्यते चेत् मूले उदाहरणं दत्तम्। अपटुत्वं व्याख्यातापि तत्र इङ्गितं कृतवान्। अपटुत्वम् इति तत्र कस्य भावप्रत्ययस्य प्राप्तिः आसीत् तत् कथयति। इह इगन्ताच्च लघुपूर्वात् इति अण् न भवति। अग्रे एकं सूत्रं पठिष्यते। इगन्ताच्च लघुपूर्वात् तेन सूत्रेण अत्र अण् इति प्रत्ययः न भवति इति भावः। सम्यक्। अतः प्रकृते अपि त्वप्रत्ययः एव भवति। कुतः? नै तत्पुरुषः वर्तते, अतः ननै पूर्वात् तत्पुरुषात् ननै पूर्वात् तत्पुरुषात् चतुरसङ्गतलवणवटयुधकतरसेभ्यः इत्यनेन सूत्रेण निषेधः भवति इति भावः। त्वप्रत्ययः एव भवति, तस्य भावस्तु खलु इत्यनेन। अग्रे पुनः उदाहरति। न उदाहरणद्वयमेव दत्तं तावदेव। प्रत्युदाहरति इदानीं। कथयति किम्? नै पूर्वात् किम् इति पृच्छति, एवं खलु। नै पूर्वात् इति कुतः उच्यते? कथयति बार्हस्पत्यं। बृहस्पतिशब्दस्य नै पूर्वकत्वं नास्ति खलु, एवं खलु। अतः नै पूर्वकत्वं नास्ति इति कृत्वा प्रकृते भावार्थप्रत्ययस्य यकः निषेधः न भवति। अतः कथयति पत्यन्तपुरोहितादिभ्यो यक् इति यगेव प्रकृते भवति इति भावः। केन? नाम कः अर्थः, कः विग्रहः अत्र चेत् बृहस्पतेः भावः इति विग्रहः। बृहस्पति इति तत्र षष्ठ्यन्तात् क्षन्तव्य यक् प्रत्ययः भवति। बृहस्पति यक् कित्वादादिवृद्धिः ऋवर्णस्थाने आर् इति वृद्धिः भवति। बार्हस्पति य पुनः इकारलोप बार्हस्पतु य बार्हस्पत्य। तदनन्तरं बार्हस्पत्यम् इति रूपं तत्र भवति इति। सम्यक्। अग्रे पुनः प्रत्युदाहरणम्। आम्, यदि नै पूर्वात् इति नोच्येत तर्हि नै पूर्वः नास्ति यः शब्दः, तस्मादपि तत्र भावप्रत्ययस्य निषेधः स्यात्। तेन बार्हस्पत्यम् इति रूपं न स्यात्, बृहस्पतित्वम् इति रूपं स्यात्। अपेक्षितं तु बार्हस्पत्यम्। सम्यक्। अग्रे कथयति नै पूर्वात् तत्पुरुषात् इत्युक्तम् इत्यपि अस्ति खलु। यतः नै पूर्वत्वं तत्पुरुषे एव भवति इति नास्ति खलु। बहुव्रीहौ अपि भवितुम् अर्हति खलु। अविद्यमानः पुत्रः अपुत्रः इत्यादौ दृष्टं खलु अस्माभिः, वा न वा? अतः तत्र कथयति आपटवम् इति उदाह्रियते मूले। नास्य किं कथयति? तत्पुरुषात् किं नास्य पटवः सन्ति इति अपटुः तस्य भावः आपटवम्। नास्य पटवः सन्ति इत्यत्र बहुव्रीहिः वर्तते, अथवा न विद्यन्ते पटवः यस्य, एवं खलु। कथयति इगन्ताच्च लघुपूर्वात् इति अण्।
तेन सूत्रेण तत्र अणप्रत्ययः भवति। अपटु अ गुणः अपटो अ अणित्वात् आदिवृद्धिरपि भवति खलु। आपटो अ अवादेशः एचोऽयवायवः। आपटव आपटव सु अं पूर्वरूपम् आपटवम् इति रूपं सिद्धं भवति। कथयति व्याख्याता अपटुशब्दात् बहुव्रीहित्वात् नाम बहुव्रीहित्वं तत्र वर्तते। तस्य बहुव्रीहित्वं कथं वर्तते इत्यस्य विग्रहादिकम् अस्माभिः दृष्टमेव, एवं खलु। बहुव्रीहित्वात् तत्पुरुषत्वाभावात् नाम तत्पुरुषत्वम् अत्र नास्ति। नञ् पूर्वत्वं वर्तते, परन्तु तत्पुरुष समासः अयं नास्ति, अयं बहुव्रीहि समासः वर्तते। कथयति तत्पुरुषात् क्षन्तव्यः कथयति तत्पुरुषत्वाभावात् नास्याणः निषेधः इति भावः। नाम अस्य अणः निषेधः न भवति इति भावः। अतः अण अत्र भवत्येव इति भावः। अतः अपटोः भावः आपटवम् इति रूपं भवत्येव इति भावः। सम्यक्। इदानीं कश्चन निषेधः सूत्रे एव उक्तः। सम्यक्। नाम नञ् तत्पुरुषोऽपि वर्तते, परन्तु नञ् तत्पुरुषे एते शब्दाः यदि उत्तरपदत्वेन सन्ति तदा अपि अयं निषेधः न प्रवर्तते। एवं खलु। तत्र यथा यथम् अग्रे भावप्रत्ययः यः वर्तते तस्य प्रवृत्तिः भवत्येव इति भावः। सम्यक्। अतः तत्र कथयति तत्पुरुषात् किं नैव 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 अचतुर इति किं न चतुरसङ्गत इति खलु विग्रहः कृतः अस्माभिः। तर्हि तत्र अचतुर इति कुतः उच्यते? तत्र अचतुर इति तु निषेधार्थं तत्र अ इति उक्तं वर्तते, एवं खलु। उदाहरणानि तु अत्र सर्वाणि अपि इमानि नञ् तत्पुरुषयुक्तान्येव भविष्यन्ति। तत्र सूक्ष्मतया अवधानं कुर्वन्तु, अन्यथा भ्रमः भवति अत्र। अस्तु, उदाहरणानां सिद्धिवेलायां स्वतः स्फुटं भविष्यति। किमस्ति अग्रे उदाहरणं तत्र आचतुर्यम् इति। तर्हि अत्र आदौ नञ् तत्पुरुषः कर्तव्यः। कथं? न चतुरः अचतुरः वा न वा? ततः अत्र इदं वक्तव्यम् अचतुरस्य भावः आचतुर्यम् इति भवति। कथयति अग्रे ब्राह्मणादित्वात् ष्यञ् गुणवचनब्राह्मणादिभ्यः कर्मणि च इति सूत्रमग्रे पठिष्यते। तेन सूत्रेण ष्यञ् इति भावप्रत्ययः अत्र भवति। भावश्च कः सः अस्माभिः पूर्वं पठितः एव, एवं खलु। प्रकृतिजन्यबोधे प्रकारो भावः। सम्यक्। ततः तत्र आम् ष्यञः य अवशिष्यते, आदिवृद्धिः भवति। आचतुर य यस्य चैतन्येन अकारलोपः भवति। आचतुर्य आचतुर्या सु अं पूर्वरूपम् आचतुर्यम् इति रूपं सिद्धं भवति। अग्रे रूपं दत्तमस्ति आवट्यम्, परन्तु नैव, मूले तु इतोपि अन्यदपि रूपं स्यात्। आचतुर्यमिति दत्तं खलु। आसङ्गत्यं व्याख्यायामपि अस्ति, क्षन्तव्यः। आसङ्गत्यं कथयति असङ्गतशब्दात् ष्यञ् पूर्वदेव ब्राह्मणादित्वादेव अत्रापि ष्यञ् वक्तव्यः। गुणवचनं ब्राह्मणादिभ्यः कर्मणि चैतन्येन। अतः असङ्गतशब्दात् ष्यञ् भवति। असङ्गतस्य भावः इत्यस्मिन् अर्थे। तर्हि असङ्गतष्यञ् पूर्वतादिवृद्धिः अन्यानि कार्याणि च आसङ्गत्यम् इति रूपं सिद्धं भवति। अग्रे किम्? लवणशब्दः वर्तते खलु। सङ्गतशब्दानन्तरं लवणशब्दः वर्तते। तद्विषये व्याख्यात्रा न उक्तं किमपि, मूले अस्ति। मूले रूपं प्रदत्तं किम्? आलवण्यं। कथं विग्रहः? अलवणस्य भावः, न लवणम् अलवणम्, अलवणस्य भावः आलवण्यं। सम्यक्। अलवणशब्दात् ष्यञ् प्रत्ययः अत्रापि गुणवचनब्राह्मणादिभ्यः कर्मणि चैतन्येन भवति। तदेव कथयति व्याख्याता अलवणशब्दात् ष्यञ्। अतः आलवणय णकारोत्तरवर्तिनः कारस्य लोपः। आलवण्य आलवण्य सु अं पूर्वरूपं च विधाय आलवण्यम् इति सिद्धं भवति।
सम्यक्। एवमेव तत्र अग्रे शब्दः वर्तते वट इति शब्दः। तस्य उदाहरणं मूले दत्तम् आवट्यं। तत्र व्याख्याता कथेनस्य न वटः अवटः सत्यम्। अवटस्य भावः आवट्यम्। अत्रापि गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यनेन षय् प्रत्ययः भवति। आवट य, अवट य आदिवृद्धिः अलोपः आवट् य आवट्य सु अम्बुरुरूपं च विधाय आवट्यम् इति रूपं प्राप्नुमः। सम्यक्। एवमेव युध इति शब्दः अग्रिमः वर्तते। तत्र उच्यते अयुधस्य भावः इति विगृह्यते। सम्यक्। तत्र न युधः अयुधः इति आदौ नञ् तत्पुरुषः कर्तव्यः भवति। अतः अयुधशब्दात् अत्रापि षय् भवति। आदिवृद्ध्यादिकमन्यत् कार्यं सर्वं विधाय आयुध्यम् इति रूपं सिद्धं भवति। अग्रे शब्दः वर्तते कत इति शब्दः वर्तते। एवं खलु। वृक्षविशेषः कत इति तत्र कथयति आकत्यम्। अकतशब्दात् षय् इति कथयति। अकतशब्दात् प्रकृते षय् प्रत्ययः भवति। अकत षय् आदिवृद्धिः अलोपः आकत् य आकत्य सु अम्बुरुरूपं च विधाय आकत्यम् इति रूपं सिद्धं भवति। सम्यक्। कतशब्दानन्तरं रसशब्दः अस्ति पश्यन्तु सूत्रे। तत्रादौ नञ् तत्पुरुषः भवति कर्तव्यः। न रसः अरसः। अरसस्य भावः अत्रापि गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यनेन षय् प्रत्ययः भवति। अरस षय्, षयः य अवशिष्यते। अरस य आदिवृद्धिः आरस य सकारोत्तरवर्धनः अकारस्य लोपः आरस् य आरस्य सु अम्पुरुरूपं च विधाय आरस्यम् इति रूपं सिद्धं भवति। रसहीनतायाः भावः इति भावः आरस्यम्। अन्तिमं शब्दं पश्यन्तु सूत्रे निषेध पदे किं तद् अलसशब्दः। कथयति व्याख्याता तत्र न लसति इति लसः। तत्र नन्दिग्रहिपचादिभ्यो लुणिन्न चैतन्येन अच् प्रत्ययः क्रियते कर्तरि। न लसति इति लसः क्षन्तव्यः। ततः पूर्वं कथयति लसति इति लसः। यः लसति सः लसः भवति। लसशब्दात् तत्र अच् प्रत्ययः लस् लस सु सस्य ऋत्विसर्गति लसः इति सिद्ध्यति। ततः नञ् तत्पुरुषः क्रियते। न लसः अलसः। न लसः इत्यत्र जानन्त्येव खलु नञ् तत्पुरुष समासे पठितं किल। न लोपो नयः इत्यनेन नकारस्य लोपः भवति अ इत्येव अवशिष्यते। तत्सर्वं प्राक्तनेषु उदाहरणेषु सर्वत्र तथा तद्वदेव सर्वत्रापि अवगन्तव्यम्। तर्हि न लसः अलसः तस्मात् षय् कथयति। तस्मात् षय् तर्हि कथं विग्रहः अलसस्य भावः इति विग्रहः प्रकृते गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यनेन सूत्रेण तत्र श्यञ् इति प्रत्ययः भवति। अलस य आदिवृद्धि आलस य सकारोत्तरवर्धिनः यस्य चैतन्येन लोपः आलस् य आलस्य सु अम्पुरुरूपं च विधाय आलस्यम् इति रूपं तत्र प्राप्नुमः। सम्यक्। तर्हि एतावन्ति अत्र तत्र निषेधवाक्यसम्बन्धीनि इमानि उदाहरणानि भवन्ति। सम्यक्। तर्हि विशिष्टा काचित् व्यवस्था एतेन अस्माभिः ज्ञाता यत् नै तत्पुरुषात् न नै पूर्वात् तत्पुरुषात् त्वतलोः इत्यतः अग्रे ये भावप्रत्ययः उक्तः तेन भवन्ति। परन्तु एतान् शब्दान् वर्जयित्वा कान् चतुरसङ्गत इत्यादीन् वर्जयित्वा एवं खलु। अद्यतनपाठः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु भावकर्मार्थप्रकरणस्यास्य द्वितीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।